श्रीहनुमतरक्षास्तोत्रम् वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश
मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं
द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्
उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत्
स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्र दशास्य करमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं
दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिम् कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्छसुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काश मुदारभुजविक्रमम् कन्दर्पकोटिलावण्यम् सर्वविद्याविशारदम् श्रीरामहृदयानन्दम् भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ्र दशास्यकरमर्दनम्
उद्यद्वीक्षणको दण्डम् हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभी मुखाम्भोजं हरिं भजे। इति श्री हनुमतरक्षास्तोत्रम् सम्पूर्णम्।